कल्पानोकः पुष्पजालविलसन्नीलालकां मातृकां कान्तां कञ्जदलेक्षणां कलिमलप्रध्वंसिनीं कालिकां काञ्चीनूपुरहारदामसुभगां काञ्चीपुरीनायिकां कामाक्षीं करिकुम्भसन्निभकुचां वन्दे महेशप्रियाम् काशाभां शुकभासुरां प्रविलसत्कोशातकी सन्निभां चन्द्रार्कानललोचनां सुरुचिरालङ्कारभूषोज्ज्वलां ब्रह्मश्रीपतिवासवादिमुनिभिः संसेवितां हृद्वयां कामाक्षीं गजराजमन्दगमनां वन्दे महेशप्रिया। ऐं क्लीं सौरिति यां वदन्ति मुनयस्तत्त्वार्थरूपां परां वाचाम् आदिमकारणं हृदि सदा ध्यायन्ति यां योगिनः बालां फालविलोचनां नवजपावर्णां सुषुम्नाश्रितां कामाक्षीं कलितावतं ससुभगां वन्दे महेशप्रियाम् यत्पादाम्बुजरेणुलेशमनिशं लब्ध्वा विधत्ते विधिः विश्वं तत्परिपाति विष्णुरखिलं यस्याः प्रसादाच्चिरम् रुद्रः संहरति क्षणात् तदखिलं यन्मायया मोहितः कामाक्षीं